श्रीनिवासाय ते नमः। अपान इत्यष्टस्य सूक्तस्य कुत्सशुचिः अग्निर्गायत्री अपानः शोषोचदघमग्ने शुशुध्यारयम् अपानः शोषोचदघम् सुक्षेत्रियासु गातु यामसूया च यजामहे अपानः शोषोचदघम् प्रयध्वन्दिष्ठयेषाम् प्रास्माकासश्च सूरयाः अपानः शोषोचदघम् प्रयते अग्ने सूरयो जाये महिप्रते भयम् अपानः शोषोचदघम् प्रयदग्ने सहस्वतो विश्वतो यन्ति भानवाः अपानः शोषोचदघम् त्वं हि विश्वतो मुख विश्वतः परिभूरसि अपानः शोषोचदघम् द्विषो नो विश्वतो मुखातीनावेव पारय अपानः शोषोचदघम् स्वनः सिन्धुमिव नावयाति वर्षा स्वस्तये अपानः शोषोचदघम् वैश्वानरस्येति धृतस्य सूक्तस्य कुत्सो वैश्वानरः अग्निस्त्रष्टुप् वैश्वानरस्य सुमतोऽस्यामराजाहिकम् भुवनानामभिश्रीः इतो जातो विश्वमिदं विदष्टे वैश्वानरो यदते सूर्येण पृष्ठो दिवि पृष्ठो अग्निः पृथिव्यां पृष्ठो विश्वावोषधीराविवेश वैश्वानरः सहसा पृष्ठो अग्निः स नो दिवा सरिषः पातु नक्तम् वैश्वानरतव तत्सत्यमस्त्वस्मान् रायो मघवानः सचन्ताम् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः जातवेदस इत्येकस्य सूक्तस्य मारीचः कश्यपः जातवेदा अग्निस्त्रष्टुप् जातवेदसे सुनवामसोममराति यतो निदाहाति वेदाः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुम् दुरितात्यग्निः स यो वृषेत्येकोनविंशतिर्यस्य सूक्तस्य वार्षागिरार्द्राश्वम्बरीशः सह देवो भजमानः सुराधसः इन्द्रस्त्रष्टुप् स यो वृषा वृष्ण्येभिः समो गामहो दिवः पृथिव्याश्च सम्राट्
सतेन सत्त्वा हव्यो भरेषु मरुत्वा नो भवत्विन्द्रभूति यस्यानाप्तः सूर्यस्य वयामो भरे भरे वृत्रः शुष्मो अस्ति वृषन्तमः सखेभिः स्वेभिरेवैर्मरुत्वा नो भवत्विन्द्रभूति शिवोणयस्य रेतसो दुघानाः पन्था सोयन्ति शवसा परीताः परद्वेषाः सहिः पौंस्येभिर्मरुत्वा नो भवत्विन्द्रभूति सो अङ्गीरोभिरङ्गीरस्तमो भूद्वृषा वृषभिः सखिभिः सखासन् ऋग्मभिर्ऋग्मे गातुभिर्ज्येष्ठो मरुत्वा नो भवत्विन्द्रभूति ससोणभिर्न रुद्रेभिर्ऋभ्वा दृशाह्ये सा सख्वा अमित्रान् सनीलेभिः श्रवस्यानि तोर्वन्मरुत्वा नो भवत्विन्द्रभूति समन्युमे समगनस्य कर्तास्माकेभिर्नृभिः सूर्यं सनत् अस्मिन्नहंसस्पतिः पुरोहोतो मरुत्वा नो भवत्विन्द्रभूति तमोदयोरणयन् शूरसातौ तं क्षेमस्य क्षितयः कृण्वतत्रा स विश्वस्य करुणस्येष एको मरुत्वा नो भवत्विन्द्रभूति तमप्सन्तशवसवुत्सवेषु नरो नरमवसेतं धनाय सो अन्धे चित्तमासिज्योतिर्विदन् मरुत्वा नो भवत्विन्द्रभूति स सव्येन यमतिव्राधतश्चित् स दक्षिणे सङ्गृभीता कृतानि स कीरिणा चित्सनीता धनानि मरुत्वा नो भवत्विन्द्रभूति स्वग्रामेभिः सनीता सरथेभिर्विदे विश्वाभिः कृष्टिभिर्वा अद्य सबोंस्येभिरभिभूरशस्तेर्मरुत्वा नो भवत्विन्द्रभूति स जामिभिर्यत्समजातिमीढे जामिभिर्वा पुरुहूत एवैः अपान्तोकस्य तनयस्य देशे मरुत्वा नो भवत्विन्द्रभूति स वज्रभृद्दस्युहा भीममुग्रः सहस्रचेताः शतनीतर्भ्वा सम्रेशो न शवसा पाञ्चजन्यो मरुत्वा नो भवत्विन्द्रभूति तस्य वज्रः क्रन्दति स्मत्स्वर्षादिवो न द्वेषो रवथः शिमीवान् तं सचन्ते सनयस्तं धनानि मरुत्वा नो भवत्विन्द्रभूति यस्याजस्रं शवसामानमुग्धं परिभुजद्रोदसी विश्वतस्यै सपारिषत्क्रतोभिर्मन्दसानो मरुत्वा नो भवत्विन्द्रभूति न
यस्य देवा देवतानमर्ता आपश्च न शवसो अन्तमापुः सप्ररिक्वा त्वक्षसाक्ष्मो दिवश्च मरुत्वान्नो भवत्विन्द्रभूति रोहित्स्यावासुमदं शुर्ललामीर्युक्षाराय रुद्राश्वस्य वृषन्वन्तं बिभ्राति धूर्षरथं मन्द्राचीकेतनाहुषेषु भिक्षो एतत्यत्ता इन्द्रकृष्णमुक्तं वाषागिरा अभिक्रीडन्ति राधाः रुद्राश्वप्रष्टिभिरम्बरीषः सह देवोभयामानः सुराधाः तस्योंशिम्योंश्च पुरुहूतये वैर्हत्वा पृथिव्यां शर्वाणि बर्हीत् स नक्षेत्रं सखीभिष्विज्ञेभिः स नः सूर्यं स नाधवः सुवज्राः विश्वाहेन्द्रो हरिभक्तानो अश्वपरिकृताः सनुयामवाजम् तन्नो मित्रो वरुणो मामहन्तामदीदिः सिन्धुः पृथिवी उदाद्यौः प्रमन्दिन इति एकादशर्चस्य सूक्तस्य उत्सर्गारुद्रो जगति अन्त्याश्च दस्रस्त्रिष्टुभः प्रबन्धिने मृत्युमदर्शतापचो यः कृष्णगर्भाणिरहन् रजिष्वाना अवस्य वो वृषाणम् वज्रादक्षिणम् मरुत्वन्तम् सख्याय हवामहे योऽव्यम् सञ्जाहृषाणेन मन्युना यः शम्बरय्यो अहन्विप्रोमव्रतम् इन्द्रो यः शुष्णमशुषन्यावृणम् मरुत्वन्तम् सख्याय हवामहे यस्य द्यावापृथिवींस्यम् महद्यस्य व्रते वरुणो यस्य सूर्याः यस्येन्द्रस्य सिन्धवः षष्ठादिव्रतम् मरुत्वन्तम् सख्याय हवामहे यो अश्वानायो गवाम् गोपदर्वशीयारितः कर्मणि कर्मणि स्थिरः वीरोश्चिदिन्द्रो यो असुन्वतो वधो मरुत्वन्तम् सख्याय हवामहे यो विश्वस्य जगतः प्राणतस्पतिर्यो ब्रह्मणे प्रथमो अविन्दत् इन्द्रो योदस्योऽङ्ग्रधरा अवातीरन्मरुत्वन्तम् सख्याय हवामहे यः शूरेभिर्हव्यो यश्च भीरभिर्यो धावद्भिर्हूयते यश्च जिग्युभिः इन्द्रय्यम् विश्वा भुवनाभिसन्दधुर्मरुत्वन्तम् सख्याय हवामहे रुद्राणामेति प्रदिशा विचक्षणो रुद्रेभिर्योषा तनुते पृथुज्रयाः इन्द्रम् मनीषा अभ्यर्चति श्रुतम् मरुत्वन्तम् सख्याय हवामहे यद्वा मरुत्वः परमे सधस्थे यद्वा वमे वृजने मादयासे अथ आयाह्यध्वरन्नो अच्छाद्वायाभिश्च कृमा सत्यराधः
सोमम् सुषुमासु दक्षद्वाय हविश्च गृमा ब्रह्मवाहः अथानियुत्वः सकानो मरुद्भिरस्मिन् यज्ञे बर्हिषि मादयस्व मादयस्व हरिभिर्येत इन्द्रविश्यस्व शिप्रे विसृजस्व धेने आत्वा सुषिप्रहरयो वहन्तोषम् हव्यानि प्रतीनोजुषस्व मरुत्स्तोत्रस्य वृजनस्य गोपा वयमिन्द्रेण सनुयामवाजम् तन्नो मित्रो वरुणो मामहन्तामदीदिः सिन्धुः पृथिवी उदद्यौः इमान्तयत्येकादशर्चस्य सूक्तस्य उत्स इन्द्रो जगति अन्त्यास्तृष्टुप इमान्ते धियम् प्रभारे महो महीमस्य स्तोत्रे धिषणायत्तानये तमुत्सवे च प्रसवे च सा सहिमिन्द्रम् देवासः शवसामदन्ननो अस्य श्रवो नद्यः सप्त बिभ्रदिद्या वा क्षामा पृथिवी दर्शतम् वपुः अस्मे सूर्या चन्द्रमसाभिचक्षे श्रद्धेकमिन्द्रचरतो वितर्तुरम् तम् स्मारथम् मघवन् प्रावसातये चैत्रयन्ते अनुमदामसङ्गमे आजान इन्द्रमनसा पुरुष्टुतत्वायद्भ्यो मघवन् शर्म यच्छनः वयम् जाये मत्वया युजावृतमस्माकमम् समुदवा भरे भरे अस्मभ्यमिन्द्रवरेव सुगम् गृधिः प्रशत्रूणाम् मघवन् वृष्ण्यारुजा नानाहित्वा हवमाना जनादिमे जनानाम् धर्तरवसा विपन्यवाः अस्माकम् स्मारथमातिष्ठसातये चैत्रम् हीन्द्रनिभृतम् मनस्तव गोजिता बाहू अमीतक्रतुस्य मः कर्मन् कर्मन् शतमो दिक्खजङ्करः अकल्प इन्द्रः प्रतिमानमोजसा जना विह्वयन्ते शिशासवाः उत्ते शतान्मघवन्नुच्च भूयस उत्सहस्राद्रिजे वृष्टिशुश्रवाः अमाक्रन्द्वा धिषणादित्विषे मह्यधा रुद्राणि जिघ्नसे पुरन्दरा त्रिवृष्टिधातु प्रतिमानमोजसस्तिस्सो भूमिर्नृपते त्रीणि रोचना अधीनम् विश्वम् भुवनम् ववक्षिथा शत्रुरिन्द्रजनुषा सनादसि त्वाम् देवेषु प्रथमम् हवामहे त्वम् बभूथ पृतनासु सासहिः सेवन्नः कालमुपमन्युमुद्भितमिन्द्रः कृणोतु प्रसवे रथम् पुरः त्वञ्जीकेथनधनारुरोधितार्भे श्वाजामघवन्महत्सु च त्वामुग्रमवासे संशीशीमस्यथा न इन्द्रहवनेषु चोदया
विश्वाहेन्द्रो अधिभक्तानो अस्त्वपरिहृताः सनुयामवाजम् तन्नो मित्रो वरुणो मामहन्तामदीतिः सिन्धुः पृथिवी उदद्योः तत्त इत्यष्टर्चस्य सूक्तस्य कुत्स इन्द्रस्तृष्टुप् तत्तरिन्द्रियम् परमम् पराचेरधारयन्त कवयः पुरेणम् क्षमेदमन्यद्दिव्या अन्यदस्य समी पृच्यते समनेव केतुः सधारयत्पृथिवीम् पप्रथश्च वज्रेण हत्वा निरपः ससर्ज आहन्न हिमभिर्द्रोहिणम् व्यहन्यम् सम्मघवाससीभिः स जातो धर्मा श्रद्धथा नवोजः पुरो विभिन्दन्न च रत्विदासीः विद्वान् वज्रिन्दस्य वेहेतिमस्यार्यम् सहो वर्धयाद्युम्नमिन्द्र तदोचुषेमाणो क्षेमायुगानि कीर्तेन्यम् मघवानामबिभ्रत् उपप्रयन्दस्युहत्याय वज्रीयद्धा सोनुश्रवसेनाम दधे तदस्येदम् पश्यता भूरि पुष्टम् श्रदिन्द्रस्य धत्तन वीर्याय स गाविन्दत्सो अविन्ददश्वान् सवोषधीः सो अपःसवनानि भूरि कर्मणे वृषभाय वृष्णे सत्यसुष्माय सुनवमसोमम् य आदृत्या परिपन्थी वशूरो यज्वनो विभजन्नेति वेदाः त्वरिन्द्रप्रेव वीर्यम् जगर्जयत् ससन्तम् वज्रेण बोधयोहिम् अनत्वा पत्नी हृषितम् वयश्च विश्वे देवासो अमदन्ननुत्वा शुष्णम् विप्रङ्कुयावम् वृत्रमिन्द्र यदावधीर्विपुरः शम्बरस्य तन्नो मित्रो वरुणो मामहन्तामदीतिः सिन्धुः पृथिवी उदद्योः योनिष्ट इति वर्चस्य सूक्तस्य कुत्स इन्द्रस्तृष्टुप् योनिष्ट इन्द्रशिषते अकारितमानिषीरस्वानो नार्वा विमुच्यावयो वसायाश्वान् दोषावस्तोर्वहीयस प्रभित्वे वोत्येन रवीन्द्रमूतये गुर्णो चित्तान् सद्यो अध्वानो जगम्यात् देवासो मन्यम् दासस्यष्टम् नन्देनावक्षन् सुविताय वर्णम् अभत्मना भरते केतवेदा अभत्मना भरते फेन मुदन् क्षीरेण स्नातः कुयवस्य योषे हतेते स्याताम् प्रवणे शिफायाः युयोपनाभिरुपरस्यायोः प्रपूर्वाभिस्तिरते राष्ट्रिशूराः
पञ्चसी कोलिशी वीरपत्नी पयो हिन्वानार्भरन्ते प्रतियत्स्यानीथादर्शितस्योरोकोणाच्छासदानं जानति गात् अधस्मानो भगवन्तर्कृतादिन्मानो मघेव निःश्रपी परादाः सत्पन्न इन्द्रसूर्येषो अप्स्वनागास्वाभजजीवशंसे मान्तराम्भुजमारीरिषो न श्रद्धेदन्ते महत इन्द्रियाय अधामन्ये श्रत्ते अस्मा अधायि वृषा चोदस्व महते धनाय मानो अकृते पुरुहूतयो नाविन्द्रक्षुद्भ्यो वया आसुरिन्दाः मानो वधीरिन्द्रमा धामानः प्रिया भोजनानि प्रमोषीः आण्डमानो भगवञ्चक्रनिर्भेन्मानः पात्राभेत्सहजानुषाणि अर्वाणे हि सोमकामन्त्वाहुरयं सुतस्तस्य पिबामदाय उरुव्यथा जठर आवृषस्व विदेव न शृणुहि हूयमानः चन्द्रमा इत्येकोनविंशतिर्यस्य सूक्तस्य अप्यास्त्रितो विश्वे देवाः पङ्क्तिः अन्त्यास्तृष्टुः अष्टमी महाबृहती नवमद्या चन्द्रमा अप्स्वा अन्तरासो पर्णो धावते दिवि नवो हिरण्यनेमयः पदं विन्द्रन्ति विद्युतो वित्तं मे अस्य रोदसी अर्थमिद्वावो अर्थिन आजायायोवते पतिम् तुञ्जाते वृष्ण्यं पयः परिदाय रसं दुहे वित्तं मे अस्य रोदसी मोषु देवा अदस्वा अरवपाति दिवस्वरी मा सोम्यस्य शम्भुवः शूणे भूमकदाचन वित्तं मे अस्य रोदसी यज्ञं पृच्छाम्यवमं सदद्दूतो विरोचति कुवारतं पूर्व्यं गतं कस्तद्विभर्ति नूतनो वित्तं मे अस्य रोदसी अमीये देवास्तनतृष्वारोचने दिवः कद्वरतं कदनृतं वप्रत्नाव आहोर्वित्तं मे अस्य रोदसी कद्वरतस्य धर्णसि कद्वरोणस्य चक्षाणम् कदर्यं नो महस्पथादिक्रामे मधोढ्यो वित्तं मे अस्य रोदसी अहं सो अस्मि यः पुरा सुते वदामि कानिचित् तं माव्यन्त्याध्यो वो वृको न तृष्णजं मृगं वित्तं मे अस्य रोदसी सम्मातपन्त्यभितः सपत्नीरिव पर्षवः मोषो न शिष्णाव्यदन्ति माध्यस्तोतारं देशत
सक्रतो वित्तं मे अस्य रोदसी अमीये सप्तरश्मयस्तत्र मेनाभिरातता कृतस्तद्वेदाभ्यस्य वित्वाय रेभति वित्तं मे अस्य रोदसी अमीये पञ्चोक्षणो मध्ये तस्थुर्महो दिवः देवत्राणुप्रवाच्यं सध्रीचीनानि वा वृतुर्वित्तं मे अस्य रोदसी सुपर्णा एत आसते मध्या आरोधाने दिवः ते स्वेधन्ति पथो वृकन्तरन्तं यह्वतीरपो वित्तं मे अस्य रोदसी नव्यन्तदुःख्यं हितं देवासः सुप्रवाचनम् ऋतमर्षन्ति सिन्धावः सत्यन्तातान सूर्यो वित्तं मे अस्य रोदसी आग्नेतपत्यदुःख्यं देवेष्वस्त्याप्यम् सरः सत्तो मानुष्वदा देवान्यक्षि विदुष्टारो वित्तं मे अस्य रोदसी सत्तो होता मनुष्वदा देवान्यक्षा विदुष्टारः अग्निर्हव्यासु शोदति देवो देवेषु मेधीरो वित्तं मे अस्य रोदसी ब्रह्मा कृणोति वरुणो गातु विधन्तमीमहे व्योर्णोति हृदामतिं नव्यो जायतामृतं वित्तं मे अस्य रोदसी असौ यः पन्था आदित्यो दिवि प्रवाच्यं घृतः न स देवा अधिक्रमेतं मर्तासो न पश्यत वित्तं मे अस्य रोदसी त्रितः कूपे वाहितो देवान् हवत भूतये तच्छुश्राव बृहस्पतिः कृण्वन्नं होरणा गुरुवित्तं मे अस्य रोदसी अरुणो मा सकृद्वृगः प्रथायन्तं ददर्शहि उज्जीहिते निचाय्यातष्टेव वृष्ट्या मयि वित्तं मे अस्य रोदसी येनाङ्गूषेण वयमिन्द्रवन्तोभिष्यामवृजने सर्ववीराः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्योः इन्द्रं मित्रमिति सप्तर्चस्य सूक्तस्य कुत्सो विश्वे देवा जगति अन्त्यात् सृष्टुप इन्द्रं मित्रं वरुणमग्निमोतये मारुतं शर्धो अदितिं हवामहे रथन्न दुर्गाध्वसवः सुदानवो विश्वस्मान्नो ब्रह्मसो निष्पीवर्तना तादित्या आगता सर्वदादये भूतदेवा वृत्रतूर्येषु शम्भुवाः रथन्न दुर्गाध्वसवः सुदानवो विश्वस्मान्नो ब्रह्मसो निष्पीवर्तना
अवन्तु नः पितरः सुप्रवाचना उत देवी देवपुत्रेरुता वृथा रथन्न दुर्गाद्वासवः सुदानवो विश्वस्मान्नो अम्हासो निष्पीवर्तना शंसं वाजिनं वाजयन्निह क्षयद्वीरं भूषणं सुम्नैरीमहे रथन्न दुर्गाद्वासवः सुदानवो विश्वस्मान्नो अम्हासो निष्पीवर्तना बृहस्पते सदमिन्नः सुगङ्ग्रेधि संयोर्यत्ते मनुर्हितं तवीमहे रथन्न दुर्गाद्वासवः सुदानवो विश्वस्मानो अम्हासो निष्पीवर्तना इन्द्रं कुत्सो वृत्रहणं शचीपतिं काटे निबाढर्षिरत्मदूतये रथन्न दुर्गाद्वासवः सुदानवो विश्वस्मान्नो अम्हासो निष्पीवर्तना देवैर्नो देव्यदितर्निपातु देवस्त्रातात्रायतामप्रयुच्छन् तन्नो मित्रो वरुणो मामहन्तामदीदः सिन्धुः पृथिवी उदद्योः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।